Recording in progress. ओम श्री गुरुभ्यो नमः। न्यासम् अथ श्री आदित्य हृदय स्तोत्रम्। अस्य श्री आदित्य हृदय स्तोत्र महामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् श्री आदित्यात्मा सूर्य नारायणो देवता सर्वत्र जय सिद्ध्यर्थे जपे विनियोगः। ध्यानं जयतु जयतु सूर्यं सप्तलोकैकदीपं किरणशमितपावं क्लेशदुःखस्य नाशम् अरुणकिरणकम्यम् आदित्यमूर्तिं सकलभुवनवन्त्यं भास्करं तन्नमामि। अथ आदित्यहृदयस्तोत्रम्। ततो युक्तः परिश्रान्तं समरे चिन्तया स्थितं रावणं जाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवदैक्षसमाकम्य दृष्टम् अप्याकतोरणम् उपाकम्याब्रवीत् रामम् अगस्त्यो भगवान् ऋषिः। राम राम महाभागो शृणु मुख्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयिष्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षयं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम्। रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयश्व विवस्वन्तं भास्करं भुवनेश्वरम्। सर्वदेवात्मको एषक तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पादिकभस्तिभिः। एष ब्रह्मार्च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनतः कालक यमः सोमो ह्यहाम्पतिः। पितरो वसवः सात्यागा यश्विनौ मरुतो मनुः वायुर्वह्निप्रजा प्राणक ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यक गगः पूषा खपस्तिमान् सुवर्णसदृशो भानुको स्वर्णरेता दिवाकरः। हरिदत्वसकर्साक्षिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मदनः शम्भुको त्वष्टमार्ताण्डांशुमान् हिरण्यगर्भशिशिरक तपनो भास्करो रविः अग्निकर्पोतिते पुत्रः शङ्खशिशिरनाशनः। व्योमनादस्तमो भेति ऋक्यजुस्सामपारकः घनवृष्टिरभां मित्रक विन्ध्यवीदिप्लवङ्कमः। आतपी मण्डली मृत्युको बिङ्गलः सर्वतापनक कविर्विश्वो मगा तेजाका रक्तः सर्वभवोद्भवः। नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय किरये पश्चिमायात्रये नमः ज्योतिर्गणानां पदये दिनाधिपतये नमः। जयाय जयभद्राय हर्यश्वाय नमो नमः। नमो नमः सहस्रांशक आदित्याय नमो नमः। नमो उग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः। ब्रह्मेशानच्युदेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामिदात्मने कृतघ्नाय देवाय ज्योतिषां पदये नमः। तप्तचामिकराभाय वग्नये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे। नाशयत्येष वैभूतं तथैव सृजति प्रभुः वायत्येष तपत्येष वर्षत्येष खभस्तिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्चक्रवदश्चैव कृतॄणां फलमेव च
यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः येन मापट्सु कृच्छ्रेषु गान्धारेषु पयेषु च कीर्तयन् पुरुषः कच्चित् नावसीतदि राघव भूजयस्वैनमेकाग्रः देवदेवं जगत्पदिम् एतत् त्रिगुणितं जत्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाभागो रावणं त्वं वदिष्यसि एवमुक्त्वा तदा कर्ष्यक जगाम च यथा कथम् एतत् श्रुत्वा महातेजाः नष्टशोको भवत्तदाः धारयामास सुप्रीतक राघः प्रयतात्मवान् आदित्यं प्रेक्ष्य चत्वा तु परं हर्षमवाप्तवान् त्रिराशं यक्षुषीर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन मगतावथे तस्य त्रुधोऽभवत् अतरविरव तन्निरीक्ष्य रामं मुदितमनः परमं प्रकृष्यमानः निशिचरपदि संशयं विदित्वा सुरगणमध्यगतो वसस्वरेति सूर्यं सुन्दरलोकनादममृतं वेदान्तसारं शिवं ज्ञानं ब्रह्ममयं सुरेशममलं लोकैकचित्तं स्वयम् इन्द्रादित्यनराधिपं सुरगुरुं त्रैलोक्यचूडामणिं विष्णुब्रह्मो शिवस्वरूपहृदयं वन्दे सदा भास्करम् बाणो भास्करमार्ताण्ड सन्तरश्मि दिवाकर आयुरारोग्यमैश्वर्यं विद्यां देहि नमोऽस्तु ते। अथ आदित्य हृदयं ततो युद्धः परिश्रान्तं समरे चिन्तया स्थितं रावणं जाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवदैश्च समागम्य दृष्टम् अप्याकतोरणम् उपागम्याब्रवीत् रामम् अकस्यो भगवान् ऋषिः राम राम महाभागो शृणु मुख्यं सनातनं येन सर्वानरीन् वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावकं जपे नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्दं समुद्यन्तं देवासुरनमस्कृतं भूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मको एषः तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पादिकभिस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनथः कालक यमः सोमाह्यहाम्पतिः पितरो वसवः साध्याः यश्विनौ मरुतो मनुः वायुर्वह्निप्रजा प्राणक ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः गगः पूषा खभस्तिमान् सुवर्णसदृशो भानुको स्वर्णरेता दिवाकरः अरितस्वसकच्चाचिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मदनः शम्भुको त्वष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भः शिशिरः तपनो भास्करो रविः अग्निगर्भोतितेः पुत्रः शङ्खः शिशिरनाशनः व्योमोनादस्तमो भेदी ऋक्यजुस्सामपारकः घनवृष्टिरपां मित्रः विन्ध्यवीदिप्लवङ्गमः आतपी मण्डली मृत्तिको बिङ्गलः सर्वतापनः कविर्विश्वो महातेजाः रक्तः सर्वभवोद्भवः नक्षत्रग्रहधाराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय किरये पश्चिमायात्रये नमः ज्योतिर्गणानां पदये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशक आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः भद्रप्रबोधाय मार्ताण्डाय नमो नमः
ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामिदात्मने कृतघ्नाय देवाय ज्योतिषां पदये नमः। तप्तचामिकराभाय वक्नये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे। नाशयत्वेष वैपूथं तथैव सृजति प्रभुः वायत्येष तपत्येष वर्षत्येष खपस्तिभिः एष सुप्तेषु जागर्ति बोधेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाच्चक्रदवच्चैव कृतॄणां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः येन मापट्सु कृच्छ्रेषु कान्तारेषु पयेषु च कीर्तयन् पुरुषः कच्चित् नावसीतधिराघव भोजयस्वैनमेकाग्रक देवदेवं जगत्पदिम् एतत् त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाभागो रावणं त्वं वदिष्यसि एवमुक्त्वा तदा कर्ष्यक जगाम च यदा कदम् एतच्छ्रुत्वा महातेजाका नष्टो शाको भवत्तदा धारयामास सुप्रीतक राघवः प्रयतात्मवान् आदित्यं प्रेक्षयज्जप्त्वा तु परं हर्षमवाप्तवान् त्रिराशं यशुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्षय कृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महतावधे तस्य धृतो भवत् अत रवि प्रवदन् निरीक्ष्य रामं मुदितमनः परमं प्रकृष्य मानक निचिचरपदि संशयं विदित्वा सुरगणमध्यकदो वसस्वरेति सूर्यं सुन्दरलोकनाथममृतं वेदान्तसारं शिवं ज्ञानं ब्रह्ममयं सुरेशममलं लोकैकचित्तं स्वयं इन्द्रादित्यनरादिपं सुरगुरुं त्रैलोक्यसूडामणिं विष्णु ब्रह्मास्तिवस्वरूपहृदयं वन्दे सदा भास्करम् बाणो भास्करमार्तण्ड सण्डरश्मि दिवाकर आयुरारोग्यमैश्वर्यं विद्यां देहि नमोऽस्तु ते। तदो युक्तः परिश्रान्तं समरे चिन्तया स्थितं रावणं जाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवदैश्च समाकम्य दृष्टम् अभ्यागतोरणम् उपाकम्य प्रवीत्रामम् अकर्ष्यो भगवान् ऋषिः राम राम महाभागो शृणु गुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावकञ्जबे नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मको ह्येषक तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पादिकभस्तिभिः एष ब्रह्माच्च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनथः कालक यमः सोमो हयाम्पतिः पितरो वसवः सात्यागा यश्विनौ मरुतो मनुः वायुर्वह्निः प्राणक त्रिदुकर्ता प्रभाकरः आदित्यः सविता सूर्यक गगः पूषा खभस्तिमान् सुवर्णसदृशो भानुको स्वर्णरेता दिवाकरः हरितवत्सहस्राशिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मदनः शम्भुः कष्टमार्ताण्डांशुमान् हिरण्यगर्भः शिशिरः तपनो भास्करो रविः अग्निगर्भोत्थितेः पुत्रः शङ्खः शिशिरनाशनः व्योमनादस्तमो भेदी ऋक्यजुस्सामपारगः घनवृष्टिरपां मित्रः विद्यवीविप्लवङ्कमः
हादपि मण्डली मृत्तिको पिङ्गलः सर्वतापनग कविर्विश्वो मगा तेजाका रक्तः सर्वभवोद्भवः नक्षत्रक्रगताराणामधिपो विश्वभावनक तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय किरये पश्चिमायात्रये नमः ज्योतिर्गणानां पदये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशक आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नम पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रुद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामिदात्मने कृतघ्नाय देवाय ज्योतिषां पदये नमः तप्तचामिकराभाय वग्नये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः वायत्येष तपत्येष वर्षत्येष खपस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम् वेदाच्चक्रदवच्चैव कृतॄणां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः येन मापत्सु कृच्छ्रेषु गान्धारेषु भयेषु च कीर्तयन् पुरुषः कच्चित् नावसीतदि राघव पूजयस्वैनमेकाग्रक देवदेवं जगत्पदिम् एतत् त्रिगुणितं चत्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाभागो रावणं त्वं वदिष्यसि एवमुक्त्वा तदा कस्यक जगाम च यदा कदम् एतत् श्रुत्वा मगा तेजागा नष्टोको भवत्तदा नष्टशोको भवत्तदाः तारयामास सुप्रीतक राघः प्रयतात्मवान् आदित्यं प्रेक्षयच्चत्वा तु परं हर्षमवाप्तवान् त्रिराशम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्षय हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महतावते तस्य त्रुधोऽभवत् अत रविरवदन् निरीक्ष्य रामं मुदितमनः परमं प्रकृष्यमानः निशिचरपदि संशयं विदित्वा सुरगणमत्यकदो वसस्परेति सूर्यं सुन्दरलोकनादममृतं वेदान्तसारं शिवं ज्ञानं ब्रह्ममयं सुरेशममलं लोकैकचित्तं स्वयम् इन्द्रादित्यनराधिपं सुरगुरुं त्रैलोक्यचूडामणिं ब्रह्म विष्णु ब्रह्म शिवस्वरूपहृदयं वन्दे सदा भास्करम् बाणो भास्करमार्ताण्ड सन्तरश्ने दिवाकर आयुरारोग्यमैश्वर्यं विद्यां देहि नमोऽस्तु ते इति श्रीमद्वाल्मीकिरामायणे युद्धकाण्डे सप्तोत्तरशततम सर्गात्मकम् आदित्यहृदयस्तोत्रं सम्पूर्णम् हरिः ओम् ओम श्री गणेशाय नमः। ओम श्री गुरुभ्यो नमः। हरिः ओम्। श्री आदित्यहृदयस्तोत्रं न्यासम् अस्य श्री आदित्यहृदयस्तोत्रमहामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः
श्रीहादित्यात्मसूर्यनारायणो देवता सर्वत्र जयसिद्ध्यर्थे जपे विनियोगः हठा ध्यानं जयतु जयतु सूर्यं सप्तलोकैकदीपं किरणशमितपापं क्लेशदुःखस्य नाशम् अरुणकिरणगम्यम् आदिमादित्यमूर्त्यं भुवनवन्द्यं सकलभुवनवन्द्यं भास्करं तन्नमामि। ॐ श्रीहादित्यहृदयस्तोत्र। ॐ ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपागम्य ब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वनरीन्वत्स्वा समरे विजयुष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेशः तेजस्वी रश्मिभावनः एष देवसुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदः कालः यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्याः अश्विनौ मरुतो मनुः वायुर्वह्निः प्रजाप्राणः ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुः स्वर्णरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मतनः शम्भुः स्रष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भः शिशिरः तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः सिंहः शिशिरनाशनः व्योमनाथस्तमो बेधी युग्यजुस्सामपारगः घनरुष्टिरपामितोः विन्ध्यवीतिप्लवङ्गमः आतपे मण्डले मृत्युः पिङ्गलं सर्वतापनः कविर्विश्वो महातेजाः रक्तः सर्वसमुद्भवः भवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय अर्यश्वाय नमो नमः नमो नमः सहस्रांशः आदित्याय नमो नमः नम उग्राय वीराय
सारङ्गाय नमो नमः। नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्याद्यादित्यवर्तसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय इमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामिकराभाय वह्नये विश्वकर्मणे नमस्तमोभिघ्नाय रुचये लोकसाक्षिणे नातयत्तेष वैभूतं तथैव सृजति प्रभुः पायत्तेष तपत्तेषः वर्षत्तेष घभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष हेवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम् वेदाश्रमवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः येन मापत्कृत्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चित् नावसीदति राघव पूजयस्त्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि एवमुक्त्वा तदागस्त्यः जगाम च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतः राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परम् हर्षमवाप्तवान् त्रिराचम्यशुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य रुष्टात्मा युद्धाय समुपागतम् सर्वयत्नेन महता वदेतस्य द्रुतो भवतु अत रविरवदन्निरीक्ष्य रामम् मुदितमनः परमं प्रवृष्टमाणः निशचरपतिसंक्षयं विदित्वा सुरगणमध्यतो वचस्त्वरेति सूर्यं सुन्दरलोकनाथममृतं वेदान्तसारं शिवं ज्ञानं ब्रह्ममयं सुरेशं ममलं लोकैकचित्तस्वयम् इन्द्रादित्यनरादिपं सुरगुरुं त्रैलोक्यचूडामणि विष्णुब्रह्मशिवस्वरूपहृदयं वन्दे सदा भास्करं भानुभास्करमार्तण्डा चन्द्ररश्मे दिवाकर आयरारोग्य ऐश्वर्यं विद्यां देहि नमोऽस्तु ते। ततो युद्धपरिश्रान्तं समरे चित्तया स्थितं रावणं चाग्रतो दृष्ट्वा समुपस्थितम् दैवतश्च समागम्य द्रष्टुमभ्यागतोरणम् उपगम्य ब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वनरीन् वत्सा समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयावहं जपे नित्यम् अक्षयं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं
चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येषः तेजस्वी रश्मिभावनः एष देवसुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दप्रजापतिः महेन्द्रो धनदः कालः यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्याः यश्चिनौ मरुतो मनुः वायुर्वह्निः प्रजाप्राणः ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुः स्वर्णरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मतनः शम्भुस्त्वष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शृङ्गः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुस्सामपारगः घनसृष्टिरपामितोः विन्ध्यवीतिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः घनसृष्टिरपामितो विन्ध्यवीतिप्लवङ्गमः आतपे मण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजाः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमाद्राय नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय अर्यश्वाय नमो नमः नमो नमः सहस्रांशुः आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशनाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्तेष वैभूतं सृजति प्रभुः भूतं तथैव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वहेष रविप्रभुः येन मापुत्स्कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चित् नावसीदति राघव पूजयस्त्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि एवमुक्त तदागस्त्यः
जगाम च यथा गतम् एतत् श्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष जप्त्वा तु परम् हर्षमवाप्तवान् त्रिराचम्यशुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष रुष्टात्मा युद्धाय समुपागमत् सर्वयत्मेन महता वदेतस्य धृतो भवतो अत रवरवदननिरीक्ष रामं मुदितमनः परमं प्रवृष्यमाणः निशचरपतिसंक्षयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति सूर्यं सुन्दरलोकनाथममृतं वेदान्तसारं शिवं ज्ञानं ब्रह्ममयं सुरेशममलं लोकैकचित्तस्वयम् इन्द्रादित्यनराधिपं सुरगुरुं त्रैलोक्यचूडामणि शिवस्वरूपहृदयं वन्दे सदा भास्करम् भानुभास्करमार्ताण्डा चन्द्ररश्मे दिवाकरा आयरारोग्य ऐश्वर्यं विद्यां देहि नमोऽस्तु ते ॐ ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्याब्रवीद्रामा अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वनरीन् वत्सा समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको एषः तेजस्वी रश्मिभावनः एष देवसुरगणान् लोकान् पाति गवस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो दनदः कालः यमसोमो ह्यपाम्पतिः पितरो वसवः साध्याः यष्टिनौ मरुतस्मनुः वायुर्वह्निः प्रजाप्राणः श्रुतकर्मा प्रभाकरः आदित्यसविता सूर्यः खगः पूषा भगभस्थिमान् सुवर्णसदृशो भानुः स्वर्णरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तैर्मरीचिमान् तिमिरोत्मतनः शम्भु त्वष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भः शिशिरः तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शृङ्गः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुस्सामपारगः घनसृष्टिरपामितो विन्ध्यवीति प्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजाः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय
अर्यश्वाय नमो नमः नमो नमः सहस्रांशुः आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्ययादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय इमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्तेष वैभूतं तथैव सृजति प्रभुः पायत्तेष तपत्तेषः वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्चक्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः येन मापत्स्कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चित् नावसीदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि एवमुक्त्वा तदा गस्त्योः जमचयता गतम् चत्रुत्वा हातेन नष्टशोको भवतदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष जप्त्वा तु परम् हर्षमवाप्तवान् त्रिराचम्यशुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष रुष्टात्मा युद्धाय समुपागत्मत सर्वयत्मेन महता वदेतस्य धृतो भवतो अतरवरवदन्निरीक्ष रामं मुदितमनाः परमं प्रवृष्ट्यमाणः निशचरपति संक्षयं विदित्वा मध्यगतो वचस्त्वरेति सूर्यं सुन्दरलोकनाथममृतं वेदान्तसारं शिवं ज्ञानं ब्रह्ममयं सुरेशममलं लोकैकचित्तस्वयम् इन्द्रादित्यनराधिपं सुरगुरुं त्रैलोक्यचूडामणिं विष्णुब्रह्मशिवस्वरूपहृदयं वन्दे सदा भास्करं भानुभास्करमार्ताण्डा चन्दरश्मे दिवाकर आयरारोग्य ऐश्वर्यं विद्यां देहि नमोऽस्तु ते इति श्रीमद्वाल्मीकिरामायणे युद्धकाण्डे सम्पोत्तरशततम सर्गात्मकं श्री आदित्यहृदयस्तोत्रं सम्पूर्णं हरिः ओं श्रीगुरुभ्यो नमः। ॐ श्री गुरुभ्यो नमः। श्री आदित्यहृदयस्तोत्रम् न्यासम् अस्य श्री आदित्यहृदयस्तोत्रमहामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः श्री आदित्यात्मा सूर्यनारायणो देवता सर्वत्र जयसिद्ध्यर्थे जपे विनियोगः। अथ ध्यानम् जयतु जयतु सूर्यं सप्तलोकैकदीपं किरणशमितपापं क्लेशदुःखस्य नाशम् अरुणकिरणगम्यम् आदिमादित्यमूर्तिं सकलभुवनवन्द्यं भास्करं तन्नमामि। अथ
आदित्यहृदयं ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं जाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपागम्याब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपेन्नित्यम् अक्षय्यं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येषः तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदः कालः यमः सोमो ह्यपापतिः पितरो वसवसाध्याः ह्यश्विनौ मरुतो मनुः वायुर्वह्निः प्रजाः प्राणः ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुः स्वर्णरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुः त्वष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भः शिशिरः तपनो भास्करो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुस्सामपारगः घनवृष्टिरपां मित्रः विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजाः रक्तसर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः सहस्रांशः आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येषः वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश कृतवश्चैव कृतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः येनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चित् नावसीदति राघव पूजयस्वैनमेकाग्रः देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्त्वा तदागस्त्यः जगाम च यथागतम् एतत् श्रुत्वा महातेजाः नष्टशोको भवत्तदा धारयामास सुप्रीतः राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत्
अथ रविरवदन्निरीक्ष्य रामं मुदितमनः परमं प्रहृष्यमाणः निशिचरपतिसंशयविदित्वा सुरगणमध्यगतो वचस्वरेति ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपागम्याब्रवीद् रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयिष्यसि आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षय्यं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करन् भुवनेश्वरं सर्वदेवात्मको ह्येषः तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गपस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदः कालः यमः सोमो ह्यपापतिः पितरो वसवसाध्याः ह्यश्विनौ मरुतो मनुः वायुर्वह्निः प्रजाः प्राणः ऋतुकर्ता प्रभाकरः आदित्य सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुः स्वर्णरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्त सप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुः त्वष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भः शिशिरः तपनो भास्करो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुस्सामपारगः घनवृष्टिरपामित्रः विन्ध्यवीथीप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजाः रक्तसर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जय भद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशः आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येषः वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च कृतवश्चैव ऋतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः येन मापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चित् नावसीदति राघव पूजयस्वैनमेकाग्रः देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्त्वा तदागस्त्यः जगाम च यथागतम् एतत् श्रुत्वा महातेजाः नष्टशोको भवत्तदा धारयामास सुप्रीतः राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा
युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अथ रविरवदन्निरीक्ष्य रामं मुदितमनः परमं प्रहृष्यमाणः निशिचरपतिसंशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं जाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपागम्याब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसि आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपेन्नित्यम् अक्षय्यं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येषः तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदः कालः यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्याः ह्यश्विनौ मरुतो मनुः वायुर्वह्निः प्रजाः प्राणः ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुः स्वर्णरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुः त्वष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भः शिशिरः तपनो भास्करो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुस्सामपारगः घनवृष्टिरपां मित्रः विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजाः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जय भद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशः आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येषः वर्षत्येष गभस्तिभिः येष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम् वेदाश्च कृतवश्चैव ऋतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः येन मापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चित् नावसीदति राघव पूजयस्वैनमेकाग्रः देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्ववधिष्यसि एवमुक्त्वा तदागस्त्यः जगाम च यथागतम् एतच्छ्रुत्वा महातेजाः नष्टशोको भवत्तदा धारयामास सुप्रीतः राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्
रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अथ रविरवदन्निरीक्ष्य रामं मुदितमनः परमं प्रहृष्यमाणः निशिचरपतिसंशयविदित्वा सुरगणमध्यगतो वचस्त्वरेति सूर्यं सुन्दरलोकनाथममृतं वेदान्तसारं शिवं ज्ञानं ब्रह्ममयं सुरेशममलं लोकैकचित्तं स्वयम् इन्द्रादित्यनराधिपं सुरगुरुं त्रैलोक्यचूडामणिं विष्णुब्रह्मशिवस्वरूपहृदयं वन्दे सदा भास्करं भानो भास्करमार्ताण्ड चण्डरश्मे दिवाकर आयुरारोग्यमैश्वर्यं विद्यां देहि नमोऽस्तु ते इति श्रीमद्वाल्मीकिरामायणे युद्धकाण्डे सप्तोत्तरशततम सर्गात्मकम् आदित्यहृदयस्तोत्रं सम्पूर्णम्।